निरंजन येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रारन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तुष्टो यमानोऽप्य गुणो विभुर्विजयतेतरा। इदानीं वयम् अस्माकं गतवर्गस्य अनुवर्तनं कुर्मः। गतवर्गे वयं नोल्तृचौ इति सूत्रम् अस्माकं प्रचलति। नोल्तृचौ इति सूत्रे विविधसन्दर्भेषु भिन्नभिन्न उदाहरणानि तत्र प्रतिपादितानि। इदानीं वयं तं विषयम् इदानीम् अनुसरामः। पश्यामि एतावत्पर्यन्तं वयम् अन्तिमवर्गे दृष्टवन्तः, यत्र मया कृतमस्ति एषिता एष्टा इति। इतोपि कानिचन उदाहरणानि अस्मिन् प्रकरणे अस्माभिः द्रष्टव्यानि सन्ति। तदनन्तरं पुनः वयम् अग्रिमसूत्रं प्रति गच्छामः। तर्हि अग्रिमम् उदाहरणमस्ति सहिता सोढा इति अस्ति। सहिता सोढा इति उदाहरणद्वयं। तत्र त्रिच् प्रत्ययान्त तत्र वयं दृष्टवन्तः तीषसः इति सूत्रं वयं दृष्टवन्तः। तीषसः लुभ रुष रिषः इति सूत्रं दृष्टवन्तः। तस्य सूत्रस्य सन्दर्भे एतद् उदाहरणम् अस्ति। तत्र अस्ति शः मर्षणे इति धातु अस्ति। शः मर्षणे इति धातु सः शः मर्षणे इति धातु तस्य पश्यतु भुवादिगणे अस्ति। आत्मनेपदी धातु सकर्मक धातु इट् सेट् अस्ति धातु। तत्र मूलधातु शः इति अस्ति। मूलधातु शः इति अस्ति चेदपि प्रयोगदशायां तु सः इत्येव भवति। धात्वादेः सः सः इति नियमः तत्र। तेन कारणेन तत्र अस्तु नाम तदायातु तद् पश्यामः। अद्य किञ्चित् नेट् स्लो अस्ति, पश्यामः वयं यदा यदा भवति तदा पश्यामः। सः इति धातु, सः धातु तत्र मर्षणे इत्यर्थे अस्ति। सः धातु मर्षणे इत्यर्थे। तर्हि तस्मात् वयं तत्र शः इति मूलधातु, तस्मात् शः इति भवति। सः इति धातु, सः धातोः त्रिच् प्रत्ययः, सः धातोः त्रिच् प्रत्ययः। पुनरपि एकवारं स्मारयामि, मूलधातु शः अस्ति, शः मर्षणे इति, तस्मात् अग्रिमं भवति। इदानीं पश्यन्तु भवन्तः अत्र दृश्यन्ते शः मर्षणे इति भुवादि आत्मनेपदी धातु अस्ति। सहते सहेते सहन्ते इति तस्य रूपं भवति। एवमस्ति तस्य विवरणं। तर्हि शः धातु, तस्मात् पुनः एवं भवति। नोल्तृचौ इति सूत्रेण त्रिच् प्रत्ययः, तस्य विकल्पेन इट्टागमः। तद् अस्माभिः दृष्टं। तीषसः लुभ रुष रिषः इति सूत्रेण एतेभ्यः धातुभ्यः तकारादि अर्धधातुके प्रत्यये परे विकल्पेन इट् प्रत्ययः भवति इति अस्माभिः दृष्टं। तर्हि तत्र इट् प्रत्यये किं भवति? सः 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 इति भवति। सः सः अनन्तरम् इ इट् इति इ अनन्तरं तृ तृ इति भवति। सहितृ इति भवति। सहितृ इति भवति। सहितृ इति मिलितम् अभवत्। इदानीं मिलित्वा किं भवति? सहितृ इति प्रातिपदिकं
सहितृ इति प्रातिपदिकात् सुप्रत्ययः ऋकारान्त पुल्लिङ्गरूपस्य सर्वप्रक्रियाः भवति। सहिता आरौ सहिता सहितारौ सहितारः इति सिद्धरूपं भवति। अन्याः सर्वाः प्रक्रियाः समानाः भवन्ति। तत्र पुनः एतद् एवं सहिता प्रथम एकवचने सहिता इति भवति। तो प्रत्युत्तर कार्याणि वयं यदा ऋकारान्त पुल्लिङ्गशब्दस्य पूर्वं वयं गतसप्ताहे कृतवन्तः ताः प्रक्रियाः अत्र अनुवर्तनीयाः। अग्रे तदनन्तरं पुनः अग्रिमम् अस्ति तत्र इडागम अभावपक्षेपि रूपं भवति। इडागम अभावपक्षेपि तत्र रूपं भवति। इडागम अभावे तु किं भवति इति तदपि दृष्ट्वा वयम् अग्रे गच्छामः। सहत्र इति भवति। सहत्र इति स्थिते वयं जानीमः, वयं दृष्टवन्तः पूर्वं होठः इति सूत्रं वयं पठितवन्तः। होठः इति सूत्रं, तेन सूत्रेण किं भवति, सः इत्यस्य स्थाने तत्र हकारस्य स्थाने तत्र किं भवति, ठकारादेशः भवति। ठकारादेशः भवति चेत् किं भवति, सोढ इति भवति, सठ इति भवति। तत्र किं रूपमस्ति, सोढ इति अस्ति खलु। अस्तु नाम सः अनन्तरं होठः इति ठकारः, तदनन्तरं तृच् प्रत्ययः, तदनन्तरं किं भवति, अग्रे तकारस्य थकारादेशः, तदनन्तरं पुनः किं भवति द्वितीय सूत्रमस्ति झषस्तथोर्धोर्धः इति सूत्रं वयं पठितवन्तः। एतत् सर्वं पूर्वम् एकवारम् अहं केवलं सप्ताहारम्भः पुनस्मरणार्थं वदामि तावदेव। अन्यत् गतसप्ताहे एतस्य सर्वस्यापि विवरणं मया कृतमस्ति। षड् ध इति भवति, धृ इति भवति, धृ इति भवति थकारादेशः। ष्टुनाष्टुः इति सूत्रेण तत्र ढत्वं, ष्टुनाष्टुः इति सूत्रेण धकारस्य स्थाने तत्र ष्त्वं भवति। तदनन्तरं पुनः ढ, अनन्तरं पुनरपि ढ, यदा तस्य ष्टुनाष्टुः इति सूत्रेण ष्टुत्वं भवति। ष्टुनाष्टुः इति सूत्रेण ष्टुत्वं, तर्हि सठ ढ इति भवति। तत्र ठो ठे लोपः इति सूत्रमस्ति। ठो ठो ठे लोपः इति प्रथमठकारस्य लोपः। तर्हि प्रथमठकारस्य लोपे तत्र किं भवति, सा तत्र एवमस्ति, ढृ अस्ति खलु। एवं भवति, साढ्र इति भवति। साढ्र इति भवति चेत् तत्र इतोपि एकं सूत्रमस्ति, तत्र सहि वाहोरोदवर्णस्य इति सूत्रमस्ति। तत् सूत्रं वयं पठितवन्तः इति अहं स्मरामि, तथापि एकवारं दर्शयामि। सहि वहोरोदवर्ण वहोरोदवर्णस्य, भवतां स्क्रीन् मध्ये दृश्यते, सहि वहोरोदवर्णस्य इति सूत्रं। तत्र सहि अनन्तरं वहि, पश्यतु, सहि वहोः ओत् अवर्णस्य ओकारादेशः भवति। सः धातु वः धातु उत्तरपदे ढ्रलोपे, यदा ढकारस्य लोपः यत्र भवति उत्तरपदे ढ्रलोपे सहि वहोः अवर्णस्य ओत् इति, अवर्णस्य ओत् भवति। तर्हि सहि वहोः अवर्णस्य ओत् भवति चेत् अकारस्य ओकारः भवति। तर्हि सो इति भवति। तदनन्तरं पुनः ढृ इति भवति, ढृ इति भवति, सोढृ इति भवति। सोढृ इति तस्य प्रातिपदिकं, सोढृ इति प्रातिपदिकं भवति। तदनन्तरं पुनः तस्मात् सोढृ इति अभवत्, तत्र किमपि प्रातिपदिकं सोढृ इति अभवत्। तदनन्तरं तस्मात् ऋकारान्तस्य एवम् अन्यप्रक्रियाः भवन्ति। सोढृ इति प्रातिपदिकं, रैट्।
तर्हि सोढा सोढारौ सोढारः इति रूपं भवति। सोढा यः सहनं करोति, सहनं यः करोति इति अर्थे, कर्तृर्थे सोढा इति शब्दः भवति पुल्लिङ्गे। सोढा इति पुल्लिङ्गशब्दः, यः सहनं करोति इत्यर्थे अस्ति। सोढा इति प्रथम एकवचनं रूपम्, एतत् सिद्धरूपमस्ति। सोढृ इति प्रातिपदिकं भवति। एवं सहिता सोढा इति रूपद्वयं तत्र भवति। सहिता सोढा इति रूपद्वयं भवति। राइट। अथ विकल्प इडागमपक्षे सहिता इति रूपम्, इडागम अभावपक्षे सोढा इति रूपं भवति। एवं प्रक्रिया अस्ति एतस्य। तदनन्तरं पुनः अग्रे गच्छामः। एकः धातुः अस्ति दरिद्रा इति धातुः अस्ति। दरिद्रा दुर्गतौ इति धातुः अस्ति। दरिद्रा दुर्गतौ इति एकः धातुः दरिद्रा इति अस्ति। पश्यतु, दरिद्रा दुर्गतौ अदादिगणे अस्ति। अदादिगण पठित धातुः एषः। दरिद्रा इति धातु अर्थः दुर्गतौ, दुर्गति इत्यर्थे दरिद्र इति धातुः अस्ति। तस्य विषये किञ्चित् अग्रे प्रतिपाद्यते। दरिद्रातेरालोपः इति एकः नियमः अस्ति। दरिद्रातेरालोपः इति तत्र दृश्यते। पश्यन्तु भवन्तः टेक्स्ट् मध्ये, दरिद्रातेः आलोपः इति। तत्र दरिद्रातेरालोपः वक्तव्यः इति एतद् वार्तिकमस्ति। दरिद्रातेः आलोपः वक्तव्यः इति वार्तिकं। तेन किं भवति, दरिद्रता इति शब्दः भवति। तत्र दरिद्रातेः इति आलोपः वक्तव्यः, आकारस्य लोपः वक्तव्यः इत्यर्थः। आकारलोपविधायकं वार्तिकम् एतदस्ति दरिद्रा इत्यस्य। तेन किं भवति, तत्र किं भवति इति पश्यामः वयं। तत्र दरिद्रितारौ दरिद्रितारः इत्यादि रूपाणि तत्र भवन्ति। एवं दरिद्रातेरालोपः, दरिद्रतृ इति शब्दः भवति तृच्छु प्रत्यये। तत्र किमपि नास्ति, तत्र स्पष्टं विशेषतया किमपि नास्ति। पश्यतु, दरिद्रा धातु दरिद्रा दुर्गतौ इति। दरिद्राति दरिद्रितः दरिद्रति दरिद्रति इति सिद्धरूपमस्ति। अनन्तरं पुनः दरिद्रासि दरिद्रिथः दरिद्रिथ, दरिद्रामि दरिद्रिवः दरिद्रिमः इति सिद्धरूपं भवति। दरिद्रा इति धातु। दरिद्रा इति धातु दरिद्रा, अनन्तरं पृच्छु प्रत्ययः। तदनन्तरं किं भवति, स्पष्टम् आकारस्य लोपः भवति। आकारस्य लोपः भवति अनेन वार्तिकेन। वार्तिकं किम् अस्ति, दरिद्रातेरालोपः वक्तव्यः इति वार्तिकम्। दरिद्रातेः आलोपः वक्तव्यः इति अस्ति तत्र। अनन्तरं तत्र एवमस्ति, अत्र इटागमः भवति। आर्धधातुकस्य इड्वलादेः इति इडागमः। अनन्तरं तत्र तृच्छु प्रत्ययः एवं भवति। तदा आकारस्य लोपः भवति अनेन वार्तिकेन। केन वार्तिकेन, दरिद्रातेः आलोपः वक्तव्यः इति वार्तिकेन किं भवति, आकारस्य लोपः भवति। आकारस्य लोपः भवति चेत् दरिद्र इति भवति। दरिद्र इति एवमस्ति। मिलित्वा दरिद्रितृ इति प्रातिपदिकं। दरिद्रितृ इति प्रातिपदिकं भवति। पश्यतु, दरिद्रितृ इति प्रातिपदिकं, ऋकारान्तप्रातिपदिकं। ऋकारान्तप्रातिपदिकात् तत्र सुप् प्रत्यये, तदनन्तरं दरिद्रिता इति रूपं भवति। तत्र प्रथमा एकवचनं, दरिद्रिता इति प्रथमा एकवचनं। दरिद्रिता, दरिद्रितारौ दरिद्रितारः। यदा यः दरिद्रः भवति सः दरिद्रिता इति भवति। यः दरिद्रः भवति सः दरिद्रिता इति तस्य कर्तृर्थे। दरिद्रिता, दरिद्रितारौ दरिद्रितारः इति सिद्धरूपम्।
तत्र भवति। तत्र एवं एवं तस्य प्रक्रिया अस्ति। अग्रे अग्रे गच्छामः वयं। न्वलि न, नुल् प्रत्यये परे पूर्वोक्त आकारलोपः नास्ति इत्यर्थः। नुलि न इति संकेतः अस्ति। न न दरिद्रायके लोपः इति अस्ति वार्तिकं। न दरिद्रायके लोपः इति वार्तिकस्य संकेतः अस्ति सः। न दरिद्रायके लोपः। नुलि नुलि न दरिद्रायके लोपः। नुल् प्रत्यये परे अयम् आकारलोपः न भवति, न लोपः भवति। तेन किं भवति? यदा नुल् प्रत्ययः भवति चेत् वु इति भवति। नुल् प्रत्यये वु इति भवति। वु भवति चेत् अक आदेशः भवति। दरिद्रा अक इति भवति। तत् भवन्तः स्मरन्ति इदानीं नुल् प्रत्ययः युवोरनाकौ इति अक आदेशः दरिद्रा अक इति भवति। दरिद्रा अक, दरिद्रा अक इत्यत्र किं भवति? आकारः, आकारस्य लोपः न भवति। न दरिद्रायके लोपः इति वार्तिकेन, अर्थात् पूर्वतन दरिद्रातेः लोपः वक्तव्यः इति सूत्रेण वार्तिकेन लोपः भवितुमर्हति, लोपः भवितुमर्हति। परन्तु तत्र नुल् प्रत्यये परे अयं लोपः न इति, तत्र न दरिद्रायके लोपः इति अस्ति। तर्हि दरिद्रा दरिद्रा पश्यतु, दरिद्रा इति अस्ति। दरिद्रा अनन्तरं पुनः तत्र आतो युक् छिन् कृतोः इति सूत्रं वयं स्मरामः। आतो युक् छिन् कृतोः इति सूत्रेण युक्कागमः भवति। युक्कागमे यकारः अवशिष्यते, तदनन्तरम् अक। पश्यतु, एवम् अस्ति। दरिद्रा आतो युक् छिन् कृतोः सूत्रं स्मरन्ति भवन्तः? इतः पूर्वं वयं दृष्टवन्तः। आतो युक् छिन् कृतोः इति सूत्रेण तत्र किं भवति? आतो युक् छिन् कृतोः इति सूत्रेण तत्र एतद् भवति। तर्हि तत्र अक इति भवति। तर्हि इदानीं किं भवति? दरिद्राय अक, दरिद्राय अक इति भवति। तर्हि अत्र आकारस्य लोपः नास्ति, आकारस्य लोपः नास्ति इति कृत्वा तत्र किं प्रातिपदिकं भवति? दरिद्रायक, दरिद्रायक इति प्रातिपदिकं भवति। दरिद्रायक इति प्रातिपदिकं, दरिद्रायक इति प्रातिपदिकं। तस्मात् अकारान्त शब्दः भवति। ततः सुप्रत्यये दरिद्रायकः इति रूपं भवति। दरिद्रायकः इति रूपं भवति। दरिद्रायकः इति तत्र भवति। इदानीम् इदानीम् अत्र समाप्तम्। अग्रे अग्रे पश्यतु, कृत्यल्लुटः इति सूत्रमस्ति। कृत्यल्लुटो बहुलम् इत्यत्र तस्मिन् विषये एका चर्चा अस्ति। अत्र कृत्यल्लुटो बहुलम् इति वयं पठितवन्तः आरम्भसमये। कृत्यल्लुटो बहुलम् इति तत्र तयोस्तु कृत्यक्तखलर्थाः इति सूत्रस्य अनन्तरं वयं तं सूत्रं पठितवन्तः। भवन्तः स्मरन्ति, तत्र बहुलग्रहणं कृतमस्ति। तत्र 2833 2841 मध्ये वयं पठितवन्तः 34113। तत्र एवमस्ति। तस्मिन् सूत्रविषये किञ्चित् विवरणं कृत्वा तत्र वदति कृत्यल्लुटः इत्येव सूत्रमस्तु। बहुलग्रहणं तत्र कृत्यल्लुटो बहुलम् इति सूत्रे कृत्यल्लुटः इत्येव सूत्रं भवतु इति, तेनैव कार्यं सिद्धं भवति स्म इति वदति आचार्यः। तत्र यत्र इत्येव सूत्रमस्तु इत्यस्य आशयः बहुलग्रहणं तत्र किञ्चित् विशिष्टम् उद्देशं मनसि स्थापयित्वा आचार्यः कृतवान् इति अस्ति। अन्यथा केवलं कृत्यल्लुटः इति तत्र केवलं कृत्यल्लुटः इत्यपि कार्यं भवति स्म। तद्विहाय आचार्यः तत्र बहुलग्रहणं कृतवान्। तद् बहुलग्रहणम् आचार्यस्य किञ्चित् आचार्यस्य अन्य उद्देशः अस्ति। यत्र विहिताः ततः अन्यत्रापि स्युः इत्यर्थात्। तत्र कृत्यल्लुटः इति पश्यतु, कृत्यल्लुटः इति बहुलग्रहणस्य आवश्यकता नास्ति इति। किमर्थं? तत् पूर्वमेव
कर्मार्थे भावार्थे कृत्य अनन्तरं तत्र तप्रत्ययः अनन्तरं ल्युट् प्रत्यय कृत् तयोस्तु कृत्यक्तखलर्थाः इति सूत्रम् उक्तमस्ति। कृत्यप्रत्ययानां कृतप्रत्ययस्य खलर्थकप्रत्ययानां च भावार्थे कर्मार्थे प्रयोगः भवति इति वयं पठितवन्तः। तयोस्तु कृत्यक्तखलर्थाः इति। तदनन्तरं पुनः कृत्यल्युटः इति आचार्यस्य प्रयोगेण यत्र विहिताः ततः अन्यत्रापि स्युः इति अर्थं प्राप्नोति। यदि वयं तत्र व्याख्यां कृत्वा अर्थं प्राप्तुं शक्नुमः। बहुलग्रहणस्य आवश्यकता नास्ति। बहुलग्रहणं विना अपि कृत्यल्युटो बहुलम् इति सूत्रेण कृत्यल्युटः इत्येव सूत्रं भवति चेदपि यत्र विहिताः ततोः अन्यत्रापि स्युः इति अर्थप्राप्ति भवति। तदेव वदति। यदा बहुलग्रहणस्य उद्देशः कः? क्वचित् प्रवृत्ति, क्वचित् अप्रवृत्ति, क्वचित् द्विभाषा, क्वचित् अन्यतेव। अर्थात् यत्र विहितः ततः अन्यत्रापि भवति। तेन कारणेन वयं स्नानीयः चूर्णः इत्यादि उदाहरणं पठितवन्तः। दानीयः विप्रः, अर्थात् तत्र दानीयः विप्रः इत्यत्र कृत्यप्रत्ययः सम्प्रदानार्थे आगतः। स्नानीयं चूर्णम् इत्यत्र करणार्थे आगतः। तर्हि वस्तुतः भावार्थे कर्मार्थे भवति इति अस्ति। तद्विहाय करणार्थे अपि भवति। अनन्तरं कुत्रापि दृष्टम् अस्माभिः, सम्प्रदानार्थे अपि दृष्टं। तर्हि तद्भवत्येव, तस्य बहुलग्रहणस्य आवश्यकता नास्ति, तद्विना अपि भवति इति सिद्धान्तकौमुदीकारः तत्र व्याख्यां करोति। तस्मात् बहुलग्रहणस्य किमपि अन्य उद्देशः स्यात्। बहुलग्रहणं योगविभागार्थं। कृत्यल्युटः इति बहुलम् इति सूत्रस्य योगविभागः क्रियते। योगविभागः कथं क्रियते? कृत्यल्युटः इति एकं सूत्रं, बहुलम् इति अपरं सूत्रम् इति योगविभागः। योगविभागो नाम सूत्रविभागः, योगो नाम सूत्रम्। एवं च बहुलग्रहणं योगविभागेन कृन्मात्रस्य अर्थव्यभिचारार्थम्, अर्थात् कृत्प्रत्ययानां कस्मिन् अर्थे प्रयोगः? कर्तरि कृत् इति उक्तम्। अस्माभिः बेसिक् सूत्रद्वयं स्मर्तव्यं। किं किम्? एकं तु सर्वेपि कृत्प्रत्ययाः कर्तरि विहिताः भवन्ति। कर्तरि कृत् इति सूत्रम् आरम्भे वयं। द्वितीयं सूत्रम् अस्माभिः द्रष्टव्यं, स्मर्तव्यं। तयोस्तु किं भवति? तयोश्च किं सूत्रमस्ति? तद् आरम्भे आगतं कृत्यक्तखलर्थाः इति सूत्रम् अस्माभिः स्मरणीयमस्ति। तयोरेव, क्षम्यतां, तयोरेव कृत्यक्तखलर्थाः इति सूत्रमपि अस्माभिः स्मरणीयं। किमर्थं? कृत्यप्रत्यय, क्तप्रत्यय, खलर्थप्रत्ययानां भावार्थे कर्मार्थे प्रयोगः भवति। तर्हि कृत्प्रत्ययानां कर्तरिप्रयोगः अस्ति। तद्विहाय बहुलग्रहणेन, बहुलमिति योगविभागेन कः अर्थः भवति? यत्र कृन्मात्रस्य अर्थव्यभिचारार्थम्। अर्थव्यभिचारः नाम किमस्ति? अर्थव्यभिचारः नाम यत्र विहितः अस्ति ततोपि अन्यत्रापि भवति इत्यर्थः। अर्थात् कृत्प्रत्ययाः कर्तरि तु सन्त्येव, कृत्प्रत्ययाः कर्तरि विहिताः सन्त्येव। तद्विहाय तद्भिन्ने अर्थे अपि कुत्रचित् कृत्प्रत्ययाः भवन्ति इति आशयः स्वीकरणीयः। कृत्यल्युटे बहुलम् इति सूत्रे बहुलम् इति शब्दस्य योगविभागेन एवम् अर्थः भवति। कृत्प्रत्ययाः कर्तरि विहिताः चेदपि कुत्रचित् कर्तर्थं विहाय भिन्ने अर्थे अपि कृत्प्रत्ययानां प्रयोगः भवति इति आचार्यः अत्र सूचयति। एतेन कर्तरि कृत् इति तु अस्ति एव, कुत्रचित् भवति। तदेव कृन्मात्रस्य इत्युक्ते कृत्प्रत्ययानां किं भवति? अर्थव्यभिचारार्थम्। अर्थव्यभिचारः नाम किमस्ति? कृत्प्रत्ययानाम् अर्थः कर्ता, तस्य व्यभिचारः इत्युक्ते कर्तृभिन्ने अर्थे अपि प्रत्ययाः भवन्ति इति तद्व्यभिचारः। तदेव व्यभिचारः अस्ति। अत्र कर्तृर्थे भवन्ति एव, कर्तृर्थे भवन्ति एव, तद्विहाय अन्येषु अर्थेषु अपि कुत्रचित् भवति, सर्वदा न भवति, कुत्रचित् भवति। तस्य उदाहरणं तत्र पश्यतु। पादाभ्यां क्रियते इति पादहारकः इति प्रयोगः।
पादाभ्यां ह्रियते इति। अत्र पादहारकः इति पादाभ्यां ह्रियते इति अस्ति। पद्भ्यां यत्किमपि नयति तद् पादाभ्यां ह्रियते पादहारकः इति अस्ति। पादाभ्यां यत्किमपि नयति तद् कर्मार्थे अस्ति। तत्र पादाभ्यां ह्रियते यत् इत्यर्थे पादहारकः इति शब्दः। तत्र नुल् प्रत्ययः कर्तरि अस्ति। कारणं कृत् प्रत्ययः नुल् प्रत्ययः नुल् त्रिचौ इति सूत्रेण कर्तरि विहितः प्रत्ययः। परन्तु अत्र सः प्रत्ययः कस्मिन् अर्थे कर्मणि अर्थे प्रयुज्यते। कर्मार्थे अत्र प्रयुज्यते। तदेव तत्र पादहारकः इति रूपं भवति। पादहारकः इत्यत्र कर्तृर्थे नास्ति नुल्, अत्र कर्मार्थे नुल् प्रत्ययः अस्ति। पादाभ्यां क्रियते यत्किमपि वस्तुविशेषः पादहारकः तत्र पादहारकः इति पद्भ्याम् इति उपपदः अस्ति। ततः हृ धातु तस्मात् नुल् प्रत्ययः कर्मार्थे अनन्तरं तत्र पादहारकः इति रूपं भवति। तत्र प्रक्रियायाः हृन्यहरणे इति वयं दृष्टवन्तः पूर्वमेव वयं जानीमः। हृ धातु इतः पूर्वम् आगतमिति मन्ये। हरणे इति धातु उभयपदी अस्ति। इतः पूर्वम् आगतः धातुः, तेन कारणेन इदानीं तत्र वक्तव्यं नास्ति। पादशब्दः पाद्भ्याम् इति अस्ति। पद्भ्याम् इति तस्य तृतीया द्विवचनं। तर्हि तस्य प्रत्ययः अस्ति भ्याम् इति अस्ति। एवं भ्याम् इति भवति। पश्यतु, अनन्तरं धातु अस्ति हृ इति धातु। तदनन्तरं वु इत्यस्य स्थाने अक आदेशः, नुल् प्रत्ययः अक आदेशः एवं भवति। पादभ्यां हृ अक। अत्र तु किं भवति? उपपदसमासः भवति। उपपदसमासः भवति चेत् प्रत्ययस्य लोपः भवति। प्रत्ययस्य लोपः भवति चेत् पाद अनन्तरं हृ अनन्तरं किं भवति? अक इति भवति। पाद हृ अक इति भवति। पाद हृ अक इति स्थिते तत्र किं भवति? पुनः तत्र वृद्धि भवति। हृ इत्यस्य वृद्धि भवति। वयं जानीमः अचो ञिणिति इति। तत्र पुनः किं भवति? पाद अनन्तरं हार् अक। अक इति भवति। मिलित्वा पादहारक इति प्रातिपदिकं भवति। पादहारक इति प्रातिपदिकं भवति। तस्मात् पुनः सुप्रत्यये उत्तरे विसर्गे पादहारकः इति रूपं भवति। तर्हि कर्मणि नुल् अस्ति। अत्र कर्मणि नुल् अस्ति। कर्मणि नुल् भवितुं प्रमाणं बहुलग्रहणम् इति। बहुलस्य योगविभागः। कृत्यल्युटो बहुलम् इति सूत्रे बहुलम् इति शब्दस्य तत्र कृत्यल्युटो बहुलम् इति सूत्रस्य योगविभागः कृतः। तेन बहुलशब्देन योगेन अस्मभ्यम् एतम् अर्थं प्राप्नोति इति अर्थः। एवं पादाभ्यां ह्रियते इति पादहारकः। एवं द्वित्रि उदाहरणानि इतोपि सन्ति। माधव एव उक्तवान्, किञ्चित् दीर्घं सूत्रमस्ति एतत्। तत्र पश्यतु, एकं वार्तिकमस्ति। क्रमेः कर्तरि आत्मनेपदविषयात् कृतः इण् निषेधः वाच्यः इति वार्तिकम्। क्रमेः वार्तिकद्वयं मिलित्वा अस्ति। क्रमेः कर्तरि आत्मनेपदविषयात् कृतः
इन् निषेधः वाच्यः इति अस्ति। आत्मनेपदस्य विषयीभूतः क्रमधातु। कर्मधातु कर्मधातोः कुत्रचित् आत्मनेपदी प्रयोगः अस्ति, कुत्रचित् परस्मैपदी प्रयोगः अस्ति। तदहं वदिष्यामि। तर्हि क्रमधातु कर्मधातोः आत्मनेपदं यत्र विषयीभूतः भवति, अर्थात् आत्मनेपद विषये कर्मधातोः कर्तृर्थे विहित कृत्सप्तक कृत्प्रत्ययस्य प्राप्त इट्, तदेव कृतः इट् इति उक्तं। कृतः इट् इत्युक्ते आर्धधातुकस्य इड्वलादेः इति यः इटागमः भवति सः, तदेव वस्तुतः कृतः इट्। कृत्प्रत्ययस्य इट्, कृत्प्रत्ययस्य इट् इत्युक्ते किम्? आर्धधातुकस्य इड्वलादेः इति सूत्रेण यः इट् प्रत्ययः विधीयते सः इट् प्रत्ययः, आर्धधातुकस्य इड्वलादेः इति। तर्हि तत्र किं भवति? तस्य इट् प्रत्ययस्य निषेधः क्रियते, प्राप्त इट् तस्य निषेधः क्रियते। तत्र एतदेकं वार्तिकमस्ति। एतद् वार्तिकं स्नुक्रमोरनात्मनेपदनिमित्ते इति एकं सूत्रमस्ति। तस्मिन् सूत्रे आगतं वार्तिकमस्ति। एतत् कुत्र आगतमस्ति? स्नुक्रमोरात्मनेपदनिमित्ते इति एकं सूत्रं तत्र इदानीं दृश्यते। इदानीं अद्य किञ्चित् नेट् स्पीड् न्यूनमस्ति इति तद् इण्टर्नेट् कार्यं सम्यक् न करोति। स्नुक्रमोरात्मनेपदनिमित्ते इति सूत्रं तस्मिन् सूत्रे आगतं वार्तिकमस्ति, तस्मिन् सूत्रे अन्तर्गतं वार्तिकमस्ति एतत्। तत्र एवमस्ति स्नुक्रमोर आत्मनेपदनिमित्ते इति अस्ति। अस्तु, धातु अस्ति क्रम इति धातु, धातु अस्ति क्रम इति धातु। क्रम क्रमु इति पादविक्षेपे इति अस्ति। क्रमधातु क्रमधातु पादविक्षेपे इत्यर्थे क्रमधातोः प्रयोगः भवति। तत्र क्रमपादविक्षेपे इति धातु अत्र दृश्यते। एकनिमेषः। सर्वं भ्रमणं करोति अद्य, पूर्णम् अद्य भ्रामयति मां। किञ्चित् एकं सूत्रं द्रष्टव्यमासीत्, तदर्थमेव अहं पश्यन् अस्मि। क्रमधातु तु आगतः अस्ति। क्रमधातु भवतां पुरतः दृश्यते। कारणम् एतत् किञ्चित् महत्त्वपूर्णमस्ति, एतस्मिन् विषये अधिकं वक्तव्यमस्ति। पश्यतु, क्रमधातोः प्रयोगः भुवादिप्रकरणे परस्मैपदी अस्ति। क्रामति इत्यपि रूपमस्ति, क्राम्यति इत्यपि रूपमस्ति। क्रम इति एतत् क्रमधातु क्रमपादविक्षेपे इति धातु। तर्हि क्रमति क्राम्यति इति रूपं भवति। एतस्य एकं वैशिष्ट्यं नाम किं भवति इत्युक्ते, तत्र एतस्य धातोः क्रमधातु कस्मिन् अर्थे इति उक्तं पश्यतु। अत्र परस्मैपदी धातु अस्ति, पादविक्षेपे अर्थे परस्मैपदी धातु अस्ति। परन्तु तत्र आत्मनेपदप्रकरणे एवं एकः नियमः अस्ति। प्रोपाभ्यां समर्थाभ्याम् इति एकं सूत्रमस्ति। प्रोपाभ्यां समर्थाभ्याम् इति। प्रोपाभ्यां समर्थाभ्याम् इत्युक्ते प्र इति उपसर्गपूर्वक क्रमधातु, अनन्तरं उप इति उपसर्गपूर्वक क्रमधातु। प्रोपाभ्याम् इति अस्ति। प्रोपाभ्यां समर्थाभ्याम् इति तत्र दृश्यते। प्रोपाभ्यां समर्थाभ्याम् इति अस्ति। एतद् ओपन् न भवति, परन्तु अहं वदामि प्र उपसर्गपूर्वक क्रमधातु, उप उपसर्गपूर्वक क्रमधातु, एतयोः द्वयोरपि अत्र दृश्यते आत्मनेपदप्रयोगः भवति। एतेभ्यः आत्मनेपदस्य प्रत्ययाः भवन्ति। तेन क्रमति इति रूपमस्ति चेदपि प्रक्रमति इति न भवति, प्रक्रमते इति रूपं भवति। प्रक्रमते, उपक्रमते इति भवति। तत्र किमर्थमिति, प्र अनन्तरम् उप, एतयोः द्वयोः अर्थात् योगे
अर्थात प्र उपसर्गपूर्वक क्रम धातु उप उपसर्गपूर्वक क्रम धातु एतयोः द्वयोः प्रयोगे किं भवति आत्मनेपदी प्रयोगः भवति। तर्हि तत्र क्रम धातु आत्मनेपद विषयः जातः। पूर्वोक्तं खलु सूत्रे आत्मनेपद विषयात् इति उक्तम्। आत्मनेपद विषयः नाम यत्र धातोः आत्मनेपदत्वं भवितुम् अर्हति इति आत्मनेपद विषयः। तस्मिन् विषये व्याख्या अस्ति अग्रे। तर्हि तत्र प्र उपसर्गपूर्वक क्रम धातु इति अस्ति। प्र उपसर्गपूर्वक क्रम धातु आत्मनेपदी भवति। प्र उपसर्गपूर्वक किं भवति क्रम धातु क्रम इति धातु भवति। तस्य किं भवति प्र उपसर्गपूर्वक क्रम धातु पश्यतु एतद् आत्मनेपदमस्ति। प्रक्रम इति आत्मनेपदमस्ति। इदानीम् एतदेव आत्मनेपदविषयः इति अस्ति। एतस्मात् किं भवति तत्र क्रम धातु प्रातविक्षेप इत्यर्थे तृ भवति इति चिन्तयतु। तृच् प्रत्ययः भवति। तृ इति पश्यतु। तृच् प्रत्ययः भवति। तर्हि प्रक्रम तृ इति भवति। प्रक्रम तृ इति भवति। अत्र आत्मनेपद विषयः अस्ति धातु। किमर्थं प्र उपसर्गः अस्ति। यत्र क्रमेः कर्तरि आत्मनेपद विषय कृत् इन् निषेधः वाच्यः। अत्र अर्धधातुकस्य इड्वलादेः इति सूत्रेण अत्र इडागमः भवितुम् अर्हति। अत्र इडागमः भवितुम् अर्हति। तृ इत्यस्य कः इट् इति आगमः भवितुम् अर्हति। इट् आगमः तत्र भवितुम् अर्हति। परन्तु तत्र किमस्ति इट् आगमः न भवति। इट् आगमस्य अत्र तृ इत्यस्य इट् आगमः भवितुम् अर्हति अर्धधातुकस्य इड्वलादेः इति सूत्रेण। तस्य इडागमस्य अनेन वार्तिकेन निषेधः। प्रक्रमेः कर्तरि आत्मनेपद विषयात् कृतः इन् निषेधः इति तत्र इटः निषेधः। तर्हि किं भवति प्रक्रम तृ इत्येव भवति। प्र अनन्तरं क्रम अनन्तरं तृ इति भवति। प्रक्रमतृ इति भवति। प्रक्रमतृ इति भवति। तत्र पुनः मकारस्य अनुस्वारः भवति। मकारस्य अनुस्वारः भवति चेत् कथं भवति प्रक्रम इति भवति। प्र इति अस्ति अनन्तरं क्र इति अस्ति प्रक्र इति भवति। तदनन्तरं पुनः अनुस्वारः भवति प्रक्रम तृ इति भवति। पश्यतु पुनः अनुस्वारस्य ययि परसवर्णः अनुस्वारस्य ययि परसवर्णः इति सूत्रेण तत्र किं भवति अनुस्वारस्य परसवर्णः भवति। प्र क्र अनन्तरं न इति भवति अनन्तरं तृ भवति। अनुस्वारस्य ययि परसवर्णः इति भवति। प्र क्र न तृ मिलित्वा किं भवति प्र क्र अनन्तरं न अनन्तरं तृ इति कथं भवति प्रक्रन्तृ इति भवति। यः उत्तमं चलति इति प्रक्रन्ता इति। यः प्रकर्षेण क्रमते इति प्रक्रमते। प्रक्रमति यः उत्तमं चलति। यदा प्रातःकाले 4 वादने उत्थाय वाकिंग कृते गच्छति सः प्रक्रन्ता भवति। सः प्रक्रन्ता भवति। प्रक्रन्ता इति प्रक्रन्ता प्रक्रन्तारौ प्रक्रन्तारः तस्मात् सुप्रत्ययः ऋकारादेश तत्र ऋकारान्त शब्दः भवति। प्रथमा एकवचने प्रक्रन्ता इति रूपं भवति। प्रक्रन्ता इति तत्र रूपं भवति। प्रक्रन्ता इति तत्र एवं तत्र प्रक्रिया भवति। इदानीं भवन्तः प्रक्रियां ज्ञातवन्तः। एवम् अस्ति प्रक्रिया भवति। प्रक्रन्ता इति अस्ति।
अत्र अस्मिन् विषये पुनः अग्रे किञ्चित् विवरणमस्ति, पश्यामः वयम्। अग्रिम पेज् मध्ये अस्ति। तत्र प्रक्रन्ता इति इदानीम् एतद् रूपं जातम्। इदानीं कर्तरि इति किम् इति प्रश्नः। तत्र कर्तरि इति किमर्थं भवति? कर्तरि इति इट् निषेधः अस्ति। कर्तरि इत्युक्ते कर्तरि अर्थे यत्र भवति तत्र, यत्र कर्तृर्थः नास्ति, भावार्थे कर्मार्थे इटागमः भवति। भावार्थे कर्मार्थे इट्टागमः भवति। कारणं तत्र पश्यतु, अतः कर्तृर्थः आसीत्, प्रक्रन्त इति कर्तृर्थे अस्ति, परन्तु प्रक्रमितव्यम् इति अस्ति। प्रक्रमितव्यम् इति, प्रक्रमितव्यम् इत्यत्र भेदः न भवति, कारण तव्यप्रत्ययः कस्मिन् अर्थे अस्ति? तव्यप्रत्ययः कृत्यप्रत्ययः। कृत्यप्रत्ययः तु कर्मार्थे वा भावार्थे अस्ति। तेन यदा तव्यप्रत्ययः यत्र भवति, यत्र पश्यतु अत्र प्रक्रमतव्य, तव्यप्रत्ययः कर्मार्थे वा भावार्थे भवति, कर्तृर्थः नास्ति। कर्तृर्थः नास्ति इति कृत्वा तत्र इटागमः भवति। तत्र इटागमः भवति। प्रक्रम इ अनन्तरं तव्य इति भवति। इ तव्य इति भवति। पश्यतु, प्रक्रम इ तव्य, इ इति इटागमः, इटागमः भवति। तत्र अयं निषेधः नास्ति। तदर्थं तत्र इटागमः भवतु इति कृत्वा अत्र वार्तिके कर्तरि इति शब्दस्य प्रयोगः कृतः। अन्यथा किं भवति, अत्र कर्तरि इति प्रयोगः नास्ति, तर्हि प्र उपसर्गपूर्वक क्रमधातोः सर्वेषु कृत्प्रत्ययेषु परेषु किं भवति स्म? इटागमनिषेधः भवति स्म। इदानीं कर्तरि इति कृतं, कर्तरि इति उक्तम् इति कृत्वा किं भवति? कर्तरि प्रत्यये परे इट् निषेधः भवति, कर्मणि वा भावे वा इट् निषेधः नास्ति। तेन किं भवति? प्र क्र अनन्तरं मि इति भवति, इटागमः भुज्यत् मि इति भवति, तव्य इति प्रक्रमितव्य इति प्रातिपदिकं भवति। प्रक्रमितव्य इति प्रातिपदिकं, तस्मात् सुप्रत्यये अमादेशे पूर्वरूपे प्रक्रमितव्यम् इति रूपं भवति। तदेव तत्र प्रक्रमितव्यम् इति तत्र पश्यतु, अत्र प्रक्रमितव्यम् इति भवतां पुरतः रूपं दृश्यते। राइट? आत्मनेपदे इति किं? सूत्रे आत्मनेपदे इति किमर्थम् अस्ति? आत्मनेपदे इत्यस्य कः अर्थः इति अस्ति अर्थः। आत्मनेपद विषये इति अस्ति खलु सूत्रे, वार्तिके। अत्र वार्तिके वयं दृष्टवन्तः एकः शब्दः आत्मनेपद। पश्यतु, कर्तरि आत्मनेपद विषयात् इति अस्ति। आत्मनेपद विषयात् इति, तस्य प्रयोगस्य कः अर्थः, तस्य का आवश्यकता, तत्र विवक्षा का अस्ति आचार्यस्य इति अत्र चर्चा विषयः। तर्हि कर्तरि इति तस्य एवमस्ति, तत्र विषयद्वयमस्ति। आत्मनेपदे इति एतदर्थमस्ति। आत्मनेपदे इति यत्र आत्मनेपदविषयः भवति तत्रैव अयं नियमः अस्ति। यत्र परस्मैपदविषयः भवति तत्र तु नास्ति। आत्मनेपदविषयः कुत्र भवति? यत्र प्र उपसर्गः पूर्वे परे अस्ति, यत्र उप इति उपसर्गः भवति तत्र आत्मनेपदविषयः। यदा पश्यतु, एकम् उदाहरणं पश्यामि। अत्र पश्यतु, यदा सम् उपसर्गपूर्वक क्रमधातु इति चिन्तयतु। सम् उपसर्गपूर्वक क्रमधातु, तत्र पश्यतु, सम् उपसर्गपूर्वक क्रम इति धातु। सम उपसर्गपूर्वक क्रम धातु। समक्रम उपसर्गपूर्वक क्रम धातु परस्मैपदी अस्ति। अत्र आत्मनेपद विषयः नास्ति। आत्मनेपद विषयः नास्ति इति कृत्वा अत्र इट् निषेधः नास्ति। तृच् अस्ति, अत्र इट् निषेधः न भवति। किमर्थं न भवति? अत्र आत्मनेपद विषयः नास्ति। आत्मनेपद विषयः कुत्र अस्ति? प्र उपसर्गपूर्वे उप उपसर्गपूर्वे आत्मनेपदं भवति। अत्र आत्मनेपदं नास्ति, अत्र परस्मैपदम् अस्ति। तेन कारणेन अत्र इट् निषेधः नास्ति। तदर्थमेव सूत्रे आत्मनेपद विषये इति आत्मनेपद इति शब्दस्य प्रयोगः कृतः विशेषतया। तेन किं भवति? अत्र सम इति भवति, अनन्तरं सम अनन्तरं क्रम अनन्तरं तत्र इट्टागमः भवति, अनन्तरं तृ भवति। पश्यतु, एवं भवति।
संक्रमितृ इति शब्दः भवति। संक्रमितृ अन्य अनुस्वार एतत् सर्वं भवन्तः जानन्ति। तत्र संक्रमि एवं भवति। कथं भवति? सम् एवं भवति रूपं। सम् इति भवति। सं क्र मि तृ इति प्रातिपदिकं भवति। संक्रमितृ इति भवति। यदा प्रातिपदिक एवं अत्र इट् निषेधः नास्ति, कारणम् अत्र आत्मनेपदविषयः नास्ति, परस्मैपदविषयः अस्ति। तेन एतस्मात् संक्रमिता इति रूपं भवति। संक्रमिता इति तत्र तत्र रूपं भवति। प्रथमा एकवचनं भवति। संक्रमिता इति प्रथमा एकवचनं। संक्रमिता संक्रमिता इति प्रथमा एकवचने रूपं भवति। संक्रमितृ इति मूलशब्दः। एवम् अग्रे गच्छामः। तत्र पश्यतु, एतद् इदानीम् अन्तिमभागं प्रति वयम् आगच्छामः। संक्रमितव्यम् आत्मनेपद इति किं? संक्रमिता इति भागः जातः। अनन्यभावे विषयशब्दः। तत्र विषय इति शब्दः अस्ति। आत्मनेपद विषये इति अस्ति तत्र वार्तिके। किञ्चित् सूक्ष्मचिन्तनमस्ति अत्र। इतोपि किञ्चित् सूक्ष्मं चिन्तनं तेन प्रातःकाले सूक्ष्मचिन्तनं करोति चेत् बुद्धि वर्धते। सम्यक् अस्ति। बुद्धेः तत्र एक्ससैस् भवति, व्यायामः भवति। तत्र एवमस्ति। तत्र विषयः इति तत्र अस्ति। आत्मनेपद विषये इति अस्ति। पश्यतु, आत्मनेपद विषयात् इति अस्ति। तत्र आत्मनेपद विषयात् इति। तत्र विषय इति शब्दः कस्मिन् अर्थे प्रयुज्यते इति। तत्र विषय शब्दः अनन्यभावे इति एकस्मिन् अर्थे प्रयुज्यते इति एकः पक्षः। तदर्हत्वम् इति विषयः आत्मनेपदं भवितुम् अर्हता इति आत्मनेपद विषय इत्यस्य अर्थः। आत्मनेपद विषयात् अनन्यत्वम् इति अपरः विषयः इति अनन्यभावे विषयशब्दः इति। तत्र अनन्यभावे विषयशब्दः इति एकं व्याख्यानं। पश्यतु, अनन्यभावे विषयशब्दः। अनन्यभावे विषयशब्दः इत्युक्ते कः अर्थः? तत्र यत्र किं भवति? अनन्यभावः इत्युक्ते अविनाभावः इत्यर्थः। अनन्यभावः इति अविनाभावः। अर्थात् यत्र धातु किं भवति? विकल्पः भवति। यत्र कुत्रापि विकल्पः भवति चेत् तत्र अनुपसर्गाद् वा इति एकं सूत्रमस्ति। अनुपसर्गाद् वा इति एकं सूत्रं। तं सूत्रं वयम् एकवारं पश्यामः। तदनन्तरं वयम् अग्रे गच्छामः। एकनिमेषः। अनुपसर्गात् वा इति सूत्रं। तत् सूत्रम् ओपन् भवितुं किञ्चित् समयः भवति। एकनिमेषः। तत्र अनन्यभावः इति आत्मनेपदं विहाय अन्यभावः न भवेत्। यत्र यत्र इत्युक्ते परस्मैपदं कदापि भवितुं न अर्हति इति अनन्यभावः। इदु उदाहरणं यदा अहं वदामि, प्र उपसर्गपूर्वक क्रमधातु। प्र उपसर्गपूर्वक क्रमधातोः वैशिष्ट्यं नाम तत्र आत्मनेपदं तु निश्चयेन भवति। परस्मैपदस्य अर्हता एव नास्ति। परस्मैपदस्य विषयः एव नास्ति। तदेव अनन्यभावः इति, न अन्यभावः। अर्थात् तद् विहाय अन्यभावं न भवति। आत्मनेपदं विहाय परस्मैपदभावः तु तत्र न भवत्येव। कुत्र? प्र अनन्तरम् उप इत्यत्र। परन्तु उपसर्गरहिताद् क्रमधातोः विकल्पेन आत्मनेपदप्रत्ययाः भवन्ति। अर्थात् कोऽपि उपसर्गः नास्ति।
कोऽपि उपसर्गः नास्ति। तादृशक्रमधातुः अस्ति चेत् कर्म आत्मनेपदस्य प्रत्ययाः विकल्पेन भवन्ति। इत्युक्ते क्रमते इत्यपि रूपं भवति, क्रमति इत्यपि रूपं भवति। इति अनुपसर्गात् वा इति तत्र एकं सूत्रमस्ति। तर्हि अनुपसर्गात् वा इति सूत्रेण तत्र किं भवति? तत्र एतस्य आशयः नाम किमस्ति? यत्र आत्मनेपदस्य स्कोप् नास्ति, आत्मनेपदं विहाय अन्यस्य पदस्य स्कोप् नास्ति, तत्रैव एतद् भवति। किं भवति? तत्रैव इट्टागमस्य निषेधः भवति। यत्र आत्मनेपदं विहाय परस्मैपदं भवितुं न अर्हति, अनन्यभावः, तत्र इटागमः न भवति। परन्तु यत्र उभयमपि भवितुम् अर्हति, परस्मैपदमपि भवितुम् अर्हति, आत्मनेपदमपि भवितुम् अर्हति, तत्र इटागमः भवति इति तत्र अनन्यविषये इत्यस्य आशयः। अनन्यभावे विषयशब्दः। यदा पश्यतु, इदानीम् उदाहरणं तत्र वयं पश्यामः। इदानीम् एकनिमेषं दर्शयामि। अत्र केवलं क्रमधातुं स्वीकुर्मः वयं। केवलं क्रमधातोः अत्र किमस्ति? परस्मै आत्मनेपदस्यापि विषयः अस्ति क्रमधातुः, अत्र परस्मैपदस्यापि विषयः अस्ति। इत्युक्ते तत्र उभयमपि भवितुम् अर्हति इति एकम्। इदानीं पश्यामः, अपरं पश्यामः। यत् अत्र उभयमपि भवितुम् अर्हति। अत्र आत्मनेपदस्यापि स्कोप् अस्ति, परस्मैपदस्यापि स्कोप् अस्ति, रैट्? उभयमपि भवितुम् अर्हति। परन्तु अत्र पश्यामः वयं, उपक्रम इत्यत्र अस्ति। अत्र किमस्ति? अत्र केवलम् आत्मनेपदमेव भवति। अत्र परस्मैपदस्य स्कोप् नास्ति। आ इत्युक्ते आत्मनेपदम् इति उपरि अहं लिखितवान्। आ इत्युक्ते आत्मनेपदं, प इत्युक्ते परस्मैपदम्। तर्हि अत्र पश्यतु, पूर्वं तत्र अनन्यभावः इति विषयः अस्ति। तत्र किमस्ति? तत्र उभयमपि भवितुम् अर्हति। आत्मनेपदमपि भवितुम् अर्हति, परस्मैपदमपि भवितुम् अर्हति। उपक्रम आ इत्यत्र केवलम् आत्मनेपदमेव भवितुम् अर्हति। तर्हि आत्मनेपदमेव भवितुम् अर्हति, तत्रैव इट् निषेधः भवति। यत्र आत्मनेपदमपि भवितुम् अर्हति, परस्मैपदमपि भवितुम् अर्हति, तत्र तु इट्टागमः भवति इति एकः अर्थः। तदेव अनन्यभावे विषयशब्दः इति। तत्र अनन्यविषये इत्युक्ते तत्र आत्मनेपदस्यापि विषयः अस्ति, परस्मैपदस्यापि विषयः अस्ति। यत्र आत्मनेपदविषयः भवति तत्र इट्टागमः न भवति, यत्र परस्मैपदविषयः भवति तत्र इट्टागमः भवति इति। तत्र किं रूपं भवति? यदा क्रम इति वयं पश्यामः, केवलं क्रम, केवलं क्रमधातु, तस्मात् तृच् प्रत्ययः। पश्यतु, अत्र इट्टागमः भवति वा न वा इति विषयः। अत्र इट्टागमः भवति। किमर्थम्? अत्र केवलम् आत्मनेपद इति नियमः नास्ति, अत्र परस्मैपदम् आत्मनेपदम् इति उभयमपि अस्ति, तत्र इट्टागमः भवति। तत्र इट्टागमस्य निषेधः नास्ति। तेन कारणेन इट्टागमः भूत्वा तत्र किं भवति? क्रमितृ इति भवति। क्रमितृ इति भवति। पश्यतु, तर्हि क्रमिता, क्रमितारौ, क्रमितारः इति रूपं भवति। कारणं यदि अनन्यभावः विषये इति तत्र एवं नास्ति। तत्र आत्मनेपदमेव भवेत् इति नास्ति कर्मधातोः। अनुपसर्गाद् वा इति नियमेन आत्मनेपदमपि भवितुम् अर्हति, परस्मैपदप्रत्ययाः अपि भवितुम् अर्हन्ति इति तत्र इटागमनिषेधः नास्ति इति अनन्यभावे विषयः इत्यस्य आशयः। परन्तु एतस्य विषयशब्दस्य अन्यदपि एकं व्याख्यानम् अस्ति, तदपि वयं पश्यामः। पश्यतु, अत्र तदर्हत्वमेव तद्विषयत्वम् इति। तत्र किञ्चित् केषाञ्चन अन्येषाम् आचार्याणां पक्षे किमस्ति? यत्र धातु
आत्मनेपदं भवितुम् अर्हता अस्ति तत्र इट् निषेधः भवति इति द्वितीयं व्याख्यानम्। अपरत्र किमस्ति? अपरत्र तु आत्मनेपदं विहाय अन्यत् किमपि भवितुं न अर्हति ततः इट् निषेधः इति अस्ति। द्वितीय व्याख्या अस्ति आत्मनेपदं भवितुम् अर्हता यत्र अस्ति तत्र इट् निषेधः इति द्वितीय व्याख्यानम्। उदाहरणम् अत्र पश्यतु। अत्र कर्मधातुः अस्ति। अत्र कर्मधातोः आत्मनेपदं भवितुम् अर्हता अस्ति। किमर्थम्? आत्मनेपदप्रत्ययाः अपि भवन्ति इति अनुपसर्गात् इति उक्तम्। आत्मनेपदप्रत्ययाः अपि भवितुम् अर्हन्ति इति उक्तम्। तेन किं भवति? अत्र पश्यतु। अत्र आत्मनेपदम् अपि भवितुम् अर्हता अस्ति, परस्मैपदम् अपि भवितुम् अर्हता अस्ति। यदि अर्हता केवलम् अस्ति चेदपि तृट् निषेधः भवति, इटागमस्य निषेधः भवति। कारणम् अत्र आत्मनेपदं भवितुम् अर्हता अस्ति। तर्हि इति व्याख्याद्वयं। तेन किं भवति? अत्र क्रमधातोः क्र अनन्तरं न अनन्तरं तृ इति एवं रूपमपि अस्ति। क्रन्त्र इडागम अभावपक्षः, इडागमः न भवति। क्रन्ता क्रन्तारौ क्रन्तारः इत्यपि रूपमस्ति। क्रन्ता क्रन्तारौ कथं भवति? क्र न ता इति किं जायते? क्रन्ता इत्यपि रूपं भवति। पश्यतु इति तत्र वैशिष्ट्यं नाम अनन्यता इत्युक्ते केवलम् आत्मनेपदमेव भवति यत्र तद्विहाय अन्यत्र इटागम निषेधः न। तदर्हत्वं नाम यत्र आत्मनेपदं भवितुम् अर्हता अस्ति तत्र तत्र यत्र यत्र आत्मनेपदं भवितुम् अर्हता अस्ति तत्र तत्र इट् निषेधः भवति इति पक्षद्वयम्। तर्हि प्रथमपक्षे तत्र कर्मधातोः तृच् प्रत्यये इडागमः भवति। तदर्हता इति अर्थं स्वीकुर्मः चेत् इडागमः न भवति। किमर्थम्? अत्र आत्मनेपदमपि भवितुम् अर्हता अस्ति, परस्मैपदमपि भवितुम् अर्हता अस्ति इति तत्र विवरणम्। इति किञ्चित् दीर्घं विवरणं। तेन कारणेन पश्यतु अत्र तत्र तेन अनुपसर्गाद् वा इति विकल्पार्हस्य न निषेधः। यत्र विकल्पार्हता अस्ति तत्र निषेधः नास्ति। क्रमिता इति रूपं। तदर्हत्वमेव तद्विषयत्वं। तेन क्रन्देत्यपि केचित् इति अस्ति। इदानीम् इतोपि किञ्चित् विवरणात्मकं विषयद्वयं तत्र अस्ति। गमेरिट् इति एकं सूत्रमस्ति। एवं कुर्मः वयं। तदपि एकवारं किञ्चित् विवरणं करिष्यामि। एकं सूत्रम् अस्ति। सन्नन्तरूपाणां विषयः अस्ति। अहं न जानामि भवतां सन्नन्तरूपाणाम् अध्ययनं जातं वा न वा इति। किञ्चित् अहं दीर्घं करोमि चेत् कदाचित् भवते किञ्चित् जामिता भवति वा इति अहं न जानामि। परन्तु किञ्चित् वक्तव्यमस्ति। सूत्रम् आगतम् इति कृत्वा किञ्चित् वदामि। यदि भवते बोर् भवति चेत् अद्य किञ्चित्, परन्तु विषयः महत्त्वपूर्णः अस्ति। गमेरिट् परस्मैपदेषु इति एकं सूत्रमस्ति। गमेरिट् परस्मैपदेषु इति सप्तमाध्यायस्य द्वितीयपादे एकं सूत्रमस्ति। गमधातोः इट्टागमः भवति परस्मैपदेषु इति। तत्र गमेः धातोः सकारादेः आर्धधातुकस्य परस्मैपदेषु इडागमः भवति इति। सकारादेः आर्धधातुकस्य अर्थात् गमधातोः सकारादि आर्धधातुके परे। सकारादि आर्धधातुके परे इत्युक्ते यदा गमिष्यति इत्यत्र स्य इति भवति, अनन्तरं सन् प्रत्ययः इत्यादिकं भवति। तत् सर्वम् आर्धधातुकप्रत्यय सन्नन्त रूपाणि भवन्ति। तत्र परस्मैपदेषु इत्यस्य किञ्चित् व्याख्यां करोति आचार्यः। गमेरिट् इत्यत्र परस्मैपदग्रहणं तङानयोः अभावं लक्षयति। अर्थात् गमेरिट् इत्यत्र गमधातोः परस्मैपदी इति शब्दस्य अत्र अर्थः किं स्वीकरणीयः?
तंग प्रत्यये परे आनच् प्रत्यये परे न भवति इति तत्र तङानौ इति दर्शयति तङ आन इत्यस्य अभावः केवलं परस्मैपदप्रत्यये परे इत्यर्थः न स्वीकरणीयः अत्र परस्मैपदेषु इत्युक्ते कः अर्थः परस्मैपदप्रत्यये परे इत्यर्थः भवति परस्मैपदपरेषु परेषु इति अर्थः भवति अर्थात् तिप्तश्चि सिप्तस्तामिप्वस्मस् एतेषु परेषु इति अर्थः भवति तथा अर्थः न स्वीकरणीयः कः अर्थः स्वीकरणीयः तंग प्रत्यये परे तंग इत्युक्ते आत्मनेपदप्रत्ययेषु परेषु पुनः आनच् प्रत्यये परे आनच् इति शानच् कानच् इत्यादि प्रत्ययाः भवन्ति तेषां प्रत्ययानां विषये वयं पठामः अग्रे यदा सर्वं शत्रुशानच् इति अस्ति शत्रुशानच् इति तत्र नियमः अस्ति तत्र पठामः एतत् कृतन्तप्रकरणे एव पठामः तर्हि गमधातोः इट्ट आगमः भवति किं परे इति न वक्तव्यं किं न परे इति वक्तव्यं तंग प्रत्यये न परे तंग प्रत्यये आनच् प्रत्यये च परे न भवति गमेः इट् अन्यत्र भवति इति अर्थः स्वीकरणीयः अर्थात् गमेः इट् कदा कदा तंग प्रत्यये परे न भवति तंग इत्युक्ते आत्मनेपदप्रत्ययाः त आदां झ इत्यादि प्रत्ययाः अनन्तरम् आन प्रत्यये परे न भवति आन इत्युक्ते शानच् कानच् इत्यादि प्रत्ययाः इति केवलं जानन्तु तावदेव तद् आधारेण एतद् गमेरिट् परस्मैपदेषु इति एकं सूत्रं केवलं मनसि स्थापयतु इदानीम् अधिकचिन्तनं न करणीयं परन्तु तस्य आधारेण कश्चन एकम् उदाहरणं तत्र द्रष्टव्यमस्ति अस्माभिः किं सञ्जिगमिषिता इति एकं रूपं द्रष्टव्यमस्ति किञ्चित् इण्ट्रेस्टिङ्ग् अस्ति तद् वयं श्वः पश्यामः जिगमिषा जिगमिषति इत्यादि रूपाणि भवन्तः जानन्ति सन्नन्तरूपाणि भवन्ति यदा गन्तुम् इच्छा जिगमिषा कर्तुम् इच्छा चिकीर्षा इत्यादि रूपाणि किं भवति सन्नन्तरूपाणि भवति तर्हि सन्नन्तशब्दानामपि धातुत्वम् अस्ति सनाद्यन्तो धातवः इति तर्हि तत्र तस्मादपि किञ्चित् एवं द्वित्रि उदाहरणानि सन्ति तदपि वयं पश्यामः श्वः तदा एतस्य सूत्रस्य विवरणं समाप्तं भवति शान्तिमन्दिरेण वर्गस्य समाप्तिः क्रियते सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः